हरि बोला, हरि हरि बोला, हरि हरि बोला. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते। उत्क्रामन्तस्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यदन्तो योगिनश्चैन पश्यन्तात्मानवस्थितं जग्नो प्राकृतात्मानो नन्यः पश्यन्ति चेतसः। गामा विस्पजभूतानि धारयामि हमोजसा उष्णामि चौषधि सर्वा सोमभूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानस्तमायुक्त भजमन्यं चतुर्विध सर्वश्च चाहं हृदि सन्निविष्टो वतस्पति ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेद्यो मामेव वसङ्मूढो जानाति पुरुषोत्तमा स सर्वविभजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तम्।